कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम् यः पिबन् सततं चरितामृतसागरम् अतृप्तस्थं मुनिं वन्दे प्राचेतसमकल्मषम् गोष्पदीकृतवाराशिं शकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् श्रीरघुनन्दनपरब्रह्मणे नमः। पारायणमारभेत। श्रीमद्रामायणे आदिकाव्ये वाल्मीकिये बालकाण्डे तृतीयः सर्गः। श्रुत्वा वस्तु समग्रं तद्धर्मात्मा धर्मसंहितं व्यक्तमन्वेषते भूयो यद्वृत्तं तस्य धीमतः। శ్రీమద్ రామాయణం బాలకాండ తృతీయ సర్గలో రామాయణంలో ఉన్న విషయాలన్నీ కూడా వాల్మీకి మహర్షి సంక్షిప్త వర్ణన అంతా కూడా ఈ సర్గలో చెప్పటం జరిగింది. శ్రుత్వా వస్తు సమగ్రం తద్ధర్మాత్మా ధర్మ సంహితం వ్యక్తమన్వేషతే భూయో యద్వృత్తం తస్య ధీమతః. ఉపస్పృశ్యోదకం సమ్యక్ మునిః స్థిత్వా కృతాంజలిః ప్రాచీనాగ్రేషు దర్భేషు ధర్మేణాన్వేషతే గతిం. రామలక్ష్మణసీతాభిరాజ్ఞా దశరథేన చ సభార్యేణ సరాష్ట్రేణ యత్ప్రాప్తం తత్ర తత్వతః సహితం భాషితం చైవ గతిర్యాయచ్చ చేష్టితం తత్సర్వం ధర్మవీర్యేణ యథావత్ సంప్రపశ్యతి. స్త్రీతృతీయేన చ తదా యత్ప్రాప్తం చరతావనే సత్యసంధేన రామేణ తత్సర్వం చాన్వవేక్షితం. తతః పశ్యతి ధర్మాత్మా తత్సర్వం యోగమాస్థితః. పురా యత్తత్ర నిర్వృత్తం పాణావామలకం యథా తత్సర్వం తత్వతో దృష్ట్వా ధర్మేణ సమహాచ్యుతిః. అభిరామస్య రామస్య చరితం కర్తుముద్యతః. కామార్థగుణసంయుక్తం ధర్మార్థగుణవిస్తరం సముద్రమివ రత్నాఢ్యం సర్వశ్రుతిమనోహరం. తత్సర్వం తత్వతో దృష్ట్వా ధర్మేణ సమహాచ్యుతిః. అభిరామస్య రామస్య చరితం కర్తుముద్యతః. కామార్థగుణసంయుక్తం ధర్మార్థగుణవిస్తరం సముద్రమివ రత్నాఢ్యం సర్వశ్రుతిమనోహరం. స యథా కథితం పూర్వం నారదేన మహర్షిణా రఘువంశస్య చరితం చకార భగవాన్ ఋషిః. జన్మరామస్య సుమహద్వీర్యం సర్వానుకూలతాం లోకస్య ప్రియతాం క్షాంతిం సౌమ్యతాం సత్యశీలతాం. నానాచిత్రకథాశ్చాన్యా విశ్వామిత్రసమాగమే
जानक्याश्च विवाहञ्च धनुषश्च विभेदनम् राम राम विवादञ्च गुणाद्दाशरथेस्तथा तथाभिषेकं रामस्य कैकेय्या दुष्टभावताम् राम राम विवादञ्च गुणान्दाशरथेस्तथा तथाभिषेकं रामस्य कैकेय्या दुष्टभावताम् विघातं चाभिषेकस्य राघवस्य विवासनम् राज्ञः शोकविलापञ्च परलोकस्य चाश्रयम् प्रकृतीनां विषादञ्च प्रकृतीनां विसर्जनम् निषादाधिपतिसंवादं सूतोपावर्तनं तथा प्रकृतीनां विषादञ्च प्रकृतीनां विसर्जनम् निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनम् भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनम् वास्तुकर्मनिवेशञ्च भरतागमनं तथा प्रसादनञ्च रामस्य पितुश्च सलिलक्रियाम् पादुकाग्याभिषेकञ्च नन्दिग्रामनिवासिनम् दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासहास्यामप्यङ्गरागस्य चार्पणम् अगस्त्यदर्शनं चैव जटायोरभिसङ्गमम् पञ्चवट्याश्च गमनं शूर्पणख्याश्च दर्शनम् शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोरुत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापञ्च गृध्रराजनिबर्हणम् कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनम् शबर्यादर्शनं चैव हनुमद्दर्शनं तथा ऋष्यमूकस्य गमनं सुग्रीवेण समागमम् प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहम् वालिप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनम् कोपं राघवसिंहस्य बलानामुपसङ्ग्रहम् दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च रुक्षस्य बिलदर्शनम् प्रायोपवेशनं चापि सम्पातेश्चापि दर्शनम् पर्वतारोहणं चापि सागरस्य च लङ्घनम् समुद्रवचनाश्चैव मैनाकस्य च दर्शनम् सिंहिकायाश्च निधनं लङ्कामलयदर्शनम् रात्रौ लङ्काप्रवेशं च एकस्याधविचिन्तनम् दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् आपानभूमिगमनमवरोधस्य दर्शनम् अशोकवनिकायानां सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च रावणस्य च दर्शनम् राक्षसीतर्जनं चैव त्रिजटास्वप्नदर्शनम्
मणिप्रदानं सीताया वृक्षभङ्गं तथैव च राक्षसी विद्रवं चैव किङ्कराणां निबर्हणं ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं प्रतिप्लवनमेनाथा प्रतिप्लवनमेवाधा मधूनां हरणं तथा राघवाश्वासनं चापि मणिनिर्यातनं तथा संगमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनं विभीषणेन ससंसर्गं वधोपायनिवेदनं विभीषणेन संसर्गं वधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीतावाप्तिमरे पुरे विभीषणाभिषेकं च पुष्पकस्य च दर्शनं रावणस्य विनाशं च सीतावाप्तिमरे पुरे विभीषणाभिषेकं च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनं भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चिद् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे आदिकाव्ये बालकाण्डे तृतीयः सर्गः सम्पूर्णम्। सर्वं श्रीरामचन्द्रस्वामी पादारविन्दार्पणमस्तु। जय श्रीराम।